श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम्। श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। आनो दिवो बृहतः पर्वतादा सरस्वती यजतागन्तु यज्ञम् हवन् देवी जुजुषाणा घृताचीषग्मान्नो वाचमुषती शृणोतु। वाग्देव्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। अथ कृष्णयजुर्वेद तैत्तिरीय संहितायां प्रथमकाण्डे प्रथमः प्रश्नः प्रारम्भः। ओम इषेत्वोर्जेत्वा वाजवस्थोपाजवस्थदेवो वः सविता प्रार्पयतु श्रेष्ठतमाय कर्मण आप्यायध्वमग्निया देवभागमूर्जस्वतीः पयस्वतीः प्रजावतीरनमीवा अयक्ष्मामावस्तेन ईशत माघशगुंसो रुद्रस्य हेतिः परिवो वृणक्तु ध्रुवा अस्मिन् गोपतौ स्यात् बह्वीर्यजमानस्य पशून् पाहि। ओम यज्ञस्य घोषदसि प्रत्युष्टगुं रक्षः प्रत्युष्टा अरातयः प्रेयमगाद्धिषणा बर्हिरच्छमनुना कृता स्वधया वितष्टात आवहन्ति कवयः पुरस्ताद्देवेभ्यो जुष्टमिह बर्हिरासदे देवानां परिषूतमसि वर्षवृद्धमसि देवबर्हिर्मात्वान्वङ्मातिर्यक्पर्वतेराध्यास माच्छेत्ताते मारिषं देवबर्हिः शतवलशं विरोह सहस्रवलशा विवयगुंरुहेम पृथिव्याः संवृजः पाहि सुसंभृता त्वा संभरां यदित्यैरास्नासीन्द्राण्यै सन्नहनं पूषा ते ग्रन्थिं ग्रथ्नातु सते मास्थादिन्द्रस्य त्वा बाहुभ्यामुद्यच्छे बृहस्पतेर्मूर्ध्नाहरां युर्वन्तरिक्षमन्विः देवं गममसि। शुम्भध्वं दैव्याय कर्मणे देवयज्ञायै मातरिश्वनो घर्मोऽसि द्यौरसि पृथिव्यसि विश्वधाया असि परमेण धाम्ना दृगुंहस्वमाह्वार्वसूनां पवित्रमसि शतधारं वसूनां पवित्रमसि सहस्रधारगुं हुतस्तोको हुतो द्रप्सोऽग्नये बृहते नाकाय स्वाहा द्यावा पृथिवीभ्यागुंसा विश्वायुस्सा विश्वव्यचा सा विश्वकर्मा सम्पृच्छ्यध्वमृतावरीरूर्मिणीर्मधुमत्तमा मन्द्राधनस्य सातये सोमेन त्वात नक्ष्मीन्द्राय दधि विष्णो हव्यगुं रक्षस्व। कर्मणेवान् देवेभ्यः शकेयं वेशाय त्वा प्रत्युष्टगुं रक्षः प्रत्युष्टा अरातयो धूरसि धूर्वधूर्वन्तन्धूर्वतयोऽस्मान् धूर्वति तन्धोर्वयं वयं धूर्वामस्त्वं देवानामसि सस्नितमं पप्रितमं जुष्टतमं वह्नितमं देवहूतममकृतमसि हविर्धानन्द्रुगुंहस्वमाह्वार्मित्रस्य त्वा चक्षुषा प्रेक्षे माभेर्मा संविक्था मा त्वा हि गुंसिषमुरुवाताय देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामग्नये जुष्टन्निर्वपां यज्ञीशोमाभ्या मिदं देवानामिदमुनः सहस्फात्यै त्वा
नारात्यै सुवरभिविक्षेषं वैश्वानरं ज्योतिर्दृगुं हन्तां दुर्याद्या वा पृथिव्योरुर्वन्तरिक्षमन्विह्यदित्यास्वोपस्थे सादयां यज्ञे हव्यगुं रक्षस्व देवो वः सवितोत्पुनात्वच्छिद्रेण पवित्रेण वसोः सूर्यस्य रश्मिभिः रापो देवीरग्रे पुवो अग्रे गुवोग्र इमै यज्ञन्नयताग्रे यज्ञपतिं धत्तयुष्मानिन्द्रो वृणीत वृत्रतूर्ये यूयमिन्द्रमवृणीध्वं वृत्रतूर्ये प्रोक्षितास्थाग्नये वोजुष्टं प्रोक्षां यज्ञीशोमाभ्यागुं शुन्धध्वं दैव्याय कर्मणे देवयज्ञाय अवधूतगुं रक्षोऽवधूता अरातयोदित्यास्त्वगसि प्रतित्वा पृथिवी वेत्त्वधिशवणमसि वानस्पत्यं प्रतित्वादित्यास्त्वग्वे त्वग्नेस्तनूरसि वाचो विसर्जनं देववीतये त्वा गृह्णां यद्रिरसि वानस्पत्यः स इदं देवेभ्यो हव्यगुं सुशमिशमिश्वेशमावदोर्जमावद द्युमद्वदत वयगुं सङ्घातञ्जेष्म वरुषवृद्धमसि प्रतित्वा वरुषवृद्धं वेत्तु परापूतगुं रक्षः परापूता अरातयो रक्षसां भागोऽसि वायुर्वो विविनक्तु देवो वः सविता हिरण्यपानिः प्रतिगृह्णातु अवधूतगुं रक्षोऽवधूता अरातयोदित्यास्त्वगसि प्रतित्वा पृथिवी वेत्तु दिवस्कम्भनिरसि प्रतित्वादित्यास्त्वग्वेत्तु धिषणासि पर्वत्या प्रतित्वा दिवस्कम्भनिर्वेत्तु धिषणासि पार्वतेयी प्रतित्वा पर्वतिर्वेत्तु देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामधिवपामि धान्यमसि धिनुहि देवान् प्राणाय त्वा पानाय त्वा व्यानाय त्वा दीर्घामनुप्रसितिमायुषेधां देवो वः सविता हिरण्यपानिः प्रतिगृह्णातु भृष्टिरसि ब्रह्म यच्छापाग्नेऽग्निमामादञ्जहि निष्क्रव्यादगुं सेधा देवयजं वह निर्दग्धगुं रक्षो निर्दग्धा अरातयो ध्रुवमसि पृथिवीं दृगुंहायुर्दृगुंह प्रजान्द्रुगुंह स जातानस्मै यजमानाय पर्यूह धर्त्रमस्यन्तरिक्षं दृगुंह प्राणं दृगुंह पानं दृगुंह स जातानस्मै यजमानाय पर्यूह धरुणमसि दिवं दृगुंह चक्षुर्दृगुंह श्रोत्रं दृगुंह स जातानस्मै यजमानाय पर्यूह धर्मासि दिशो दृगुंह योनिं दृगुंह प्रजां दृगुंह स जातानस्मै यजमानाय पर्यूह चितस्थ प्रजामस्मै रयिमस्मै स जातानस्मै यजमानाय पर्यूह भृगूणामङ्गिरसां तपसा तप्यध्वं यानि घर्मे कपालान्युपचिन्वन्ति वेधसः पूष्णस्तान्यपि व्रत इन्द्रवायु विमुञ्चताम् संवपामि समापो अद्भिरग्मत समोषधयो रसेन सगुं रेवतीर्जगतीभिर्मधुमतीर्मधुमतीभिः सृज्यध्व मद्भ्यः परिप्रजातास्थसमद्भिः पृच्छ्यध्वं जनयत्यै त्वा संयौं यज्ञये त्वाग्निशोमाभ्यां मखस्य शिरोसि घर्मोऽसि विश्वायुरुप्रथस्वोरुते यज्ञपतिः प्रथतां त्वचं गृह्णीष्वान्तरितगुं रक्षोऽन्तरिता अरातयो देवस्त्वा सविताश्रपयतु वरिशिष्ठे अधिनाकेऽग्निस्ते तनुवं मातिधागग्ने हव्यगुं रक्षस्व संब्रह्मणा पृच्छ्यस्वैकताय स्वाहा द्विताय स्वाहा त्रिताय स्वाहा आदद इन्द्रस्य बाहुरसि दक्षिणः सहस्रभृष्टिः शततेजा वायुरसि तिग्मतेजाः पृथिवीदेवयजन्योषध्यास्ते मूलं माहि गुंसि शमपहतोररुः पृथिव्यै व्रजं गच्छ
गोस्थानं वर्षतु ते द्यौर्बधानदेव सवितः परमस्यां परावति शतेन पाशैर्योऽस्मान् द्वेष्टि यञ्च वयं द्विष्मस्तमतो मामौगपहतोररुः पृथिव्यै देवयजन्यै व्रजं गच्छ गोस्थानं वर्षतु ते द्यौर्बधानदेव सवितः परमस्यां परावति शतेन पाशैर्योऽस्मान् द्वेष्टि यञ्च वयं द्विष्मस्तमतो मामौगपहतोररुः पृथिव्या अदेवयजनो व्रजं गच्छ गोस्थानं वर्षतु ते द्यौर्बधान देव सवितः परमस्यां परावति शतेन पाशैर्योऽस्मान् द्वेष्टि यञ्च वयं द्विष्मस्तमतो मामौगररुस्ते दिवं मास्कानवसवस्त्वा परिगृह्णन्तु गायत्रेण छन्दसा रुद्रास्त्वा परिगृह्णन्तु त्रैष्टुभेन छन्दसा दित्यास्त्वा परिगृह्णन्तु जागतेन छन्दसा देवस्य सवितुः सवे कर्म कृण्वन्ति वेधस ऋतमस्कृतसदनमस्कृत श्रीरसि धासि स्वधास्युर्वीचासि वस्वीचासि पुरा क्रूरस्य विसृपो विरप्शिन्नुदादाय पृथिवीं जीरदानुर्यामैरयं चन्द्रमसि स्वधाभिस्तां धीरासो अनुदृश्य यजन्ते प्रत्युष्टगुं रक्षः प्रत्युष्टा अरातयोऽग्नेर्वस्तेजिष्ठेन तेजसा निष्टपामि गोष्ठं मा निर्मृक्षं वाजिनं त्वासपत्तसाहगुं सम्मार्ज्मि वाचं प्राणं चक्षुश्रोत्रं प्रजां योनिं मा निर्मृक्षं वाजिनीं त्वासपत्नसाहीगुं सम्मार्ज्म्याशासाना सौमनसं प्रजागुं सौभाग्यन्तनूम् अग्नेरनुव्रता भूत्वा सन्नह्ये सुकृतायकम् प्रजसस्त्वावयगुं सुपत्नीरुपसेदिमा अग्ने सपत्नदम्भनमदब्धासो अदाभ्यम् इमं विश्यामि वरुणस्य पाशय्यमबध्नीत सविता सुकेतः धातुश्च योनौ सुकृतस्य लोके स्योनं मे सह पत्या करोमि समायुषा सम्प्रजया समग्ने वर्चसा पुनः सम्पत्नीपत्याहं गच्छे समात्मा तनुवा मम महीनां पयोस्योषधीनागुं रसस्तस्य ते क्षीयमाणस्य निर्वपामि महीनां पयोस्योषधीनागुं रसो दब्धेन त्वा चक्षुषा वेक्षे सुप्रजास्त्वाय तेजोसि तेजोनुप्रेह्यग्निस्ते तेजो मा विनैदग्नेर्जिह्वासि शुभोर्देवानां धाम्ने धाम्ने देवेभ्यो यजुषे यजुषे भव शुक्रमसि ज्योतिरसि तेजोसि देवो वः सवितोत्पुना त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः शुक्रं त्वा शुक्रायां धाम्ने धाम्ने देवेभ्यो यजुषे यजुषे गृह्णामि ज्योतिस्त्वा ज्योतिष्यर्चिस्त्वार्चिषि धाम्ने धाम्ने देवेभ्यो यजुषे यजुषे गृह्णामि कृष्णोऽस्याखरेष्ठोऽग्नये त्वा स्वाहा वेदिरसि बर्हिषे त्वा स्वाहा बर्हिरसि सृभ्यस्त्वा स्वाहा दिवे त्वान्तरिक्षाय त्वा पृथिव्यै त्वा स्वधा पितृभ्य ऊर्ध्व बर्हिषद्भ्य ऊर्जा पृथिवीं गच्छत विष्णोस्तूपोऽस्यूर्णामृतसन्त्वा स्तृणामि स्वासस्थं देवेभ्यो गन्धर्वोऽसि विश्वावसुर्विश्वस्माधीशतो यजमानस्य परिधिर्डयीडत इन्द्रस्य बाहुरसि दक्षिणो यजमानस्य परिधिर्डयीडितो मित्रावरुणो त्वोत्तरतः परिधत्तां ध्रुवेण धर्मणा यजमानस्य परिधिर्डयीडितः सूर्यस्त्वा पुरस्तात् पातु कस्याश्चिदभिषस्त्या वीतिहोत्रं त्वा कवेद्युमन्तगुं समिधीमह्यग्ने बृहन्तमध्वरे विशो यन्त्रे स्थो वसूनागुं रुद्राणामादित्यानागुं सदसि सीदजुहूरुपभृद्ध्रुवासि घृता चीनाम्ना
प्रियेण नाम्ना प्रिये सदसि सीदयिता असदन् सुकृतस्य लोके ता विष्णो पाहि पाहि यज्ञं पाहि यज्ञपतिं पाहि मां यज्ञनियम् भुवनमसि विप्रथस्त्वाग्नेयष्टरिदं नमः जुह्वे ह्यग्निस्त्वाह्वयति देवयज्ञाय उपभृदेहि देवस्त्वा सविताह्वयति देवयज्ञाय अग्ना विष्णुमा वामवक्रमिशं विजिहाथां नामा सन्ताप्तं लोकं मे लोककृतौ कृणुतं विष्णोस्थानमसीत इन्द्रो अकृणोद्वीर्याणि समारभ्योर्ध्वो अध्वरोति विस्पृशमः कृतो यज्ञो यज्ञपतेरिन्द्रावान् स्वाहा बृहद्भाः पाहि मा अग्ने दुश्चरिता दामा सुचरिते भजमखस्य शिरोसि संज्योतिषा ज्योतिरङ्ताम् वाजस्यमाप्रसवेनोद्ग्राभेणोदग्रभीत् अथा सपत्नागुम् इन्द्रो मेणिग्राभेणाधरागुम् अकः उद्ग्राभं च निग्राभं च ब्रह्मदेवा अविवृधन् अथा सपत्नानिन्द्राग्निमे विशोचीनान् व्यस्यताम् वसुभ्यस्त्वा रुद्रेभ्यस्त्वादित्येभ्यस्त्वाक्तगुं निहाणा वियन्तु वयः प्रजां योनिं मानिर्मृक्षमाप्यायन्तामाप ओषधयो मरुतां पृषतयस्थदिवं गच्छ ततो नो वृष्टिमेरया आयुष्पा अग्ने स्यायुर्मे पाहि चक्षुष्पा अग्नेसि चक्षुर्मे पाहि ध्रुवासि यं परिधिं पर्यधत्था अग्ने देवपणिभिर्वीयमाणः तन्त एतमनुजोषं भरामि नेदेशत्वदपचेतयाति यज्ञस्य पाथ उपसमितगुं सग्स्रावभागास्थेषा बृहन्तः प्रस्तरेष्ठा बर्हिषदश्च देवा इमां वाचमभिविश्वे गृणन्त आसद्यास्मिन् बर्हिषि मादयध्वमग्नेर्वामपन्नगृहस्य सदसि सादयामि सुम्नाय सुम्निनी सुम्ने मा धत्तं धुरिधुर्यौपातमग्ने दब्धायोषीततनो अग्ने दब्धायोषीततनो पाहि माद्य दिवः पाहि प्रसिद्ध्यै पाहि दुरिष्ट्यै पाहि दुरद्मन्यै पाहि दुश्चरिता दविषन्नः पितुं कृणु सुषदायो निग्स्वाहा देवा गातुविदो गातुं वित्वा गातुमितमनसस्पत इमन्नो देवदेवेषु यज्ञग् स्वाहा वाचि स्वाहा वातेधाः उभावामिन्द्राग्नी आहुवध्या उभाराधसः सहमादयध्यै उभादातारा विशागुम्रयीणामुभावाचस्य सातये हुवेवाम् अश्रवगुं हि भूरिदावत्तरावां विजामातुरुतवाघास्यालात् अथा सोमस्य प्रयति युवभ्यामिन्द्राग्नि स्तोमं जनयामि नव्यम् इन्द्राग्नीनवतिं पुरोदासपत्नीरधूनुतं साकमेकेन कर्मणा शुचिन्नु स्तोमन्नवजातमद्येन्द्राग्निवृत्रहणा जुषेथाम् उभाहि वागुं सुहवाजो हवीमि तावाजगुं सद्य उशते धेष्ठा वयमुत्वा पथस्पते रथन्न वाजसातये धिये पूषण्ण युज्महि पथस्पथः परिपतिं वचस्या कामेन कृतो अभ्यानडर्कम् सनो रासच्छुरुधश्चन्द्राग्रा धियं धियगुं शीर्षधाति प्रपूषा क्षेत्रस्य पतिना वयगुं हितेनेव जयामसि गामश्वं पोषयित्वा सनो मृडातीदृशे क्षेत्रस्य पते मधुमन्तमूर्मिन्धेनुरिव पयो अस्मासु धुक्ष्वा मधुश्च्युतं घृतमिव सुपूतमृतस्य नः पतयो मृडयन्तु अग्नेन यसुपथाराये अस्मान् विश्वानि देव वयुनानि विद्वान् युयोध्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नम उक्तिं विधेम आदेवानामपि पन्थामगन्म यच्छक्नवाम तदनुप्रवोढुम् अग्निर्विद्वान् स यजात् सेदुहोतासो अध्वरान् स ऋतून् कल्पयाति।
యద్వాహిష్టం తదగ్నయే బృహదర్చ విభావసో महिषीवत्वद्रयस्त्वद्वाजा उदीरते अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवातोकायतनयाय संयोः त्वमग्ने व्रतपा असि देव आमर्त्येष्वा त्वं यज्ञेष्वीड्यः यद्वो वयं प्रमिनाम व्रतानि विदुषान् देवा अविदुष्टरासः अग्निष्टद्विश्वमाप्रणाति विद्वान् येभिर्देवागुं ऋतुभिः कल्पयाति। ओम प्रथमकाण्डे प्रथमः प्रश्नः समाप्तः। ओम